गुरु ब्रह्मा गुरु विष्णु गुरुदेव महेश्वर गुरु साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। सभां साध्यक्षाम् अभिवन्द्य उपस्थितान् उद्बोधयेण्यान् च दत्वा निर्दिष्टे विषये अहं किञ्चित् वक्तुकामस्मि। तत्र यद्विषयकत्वेन लिङ्गज्ञानस्य विरोधित्वं तत्त्वम् इति द्वितीयहेत्वाभाससामान्यलक्षणं तत्तत्स्थलेषु दोषवारणाय अनाहार्य प्रामाण्यज्ञानास्कन्धिते निश्चयवृत्तित्वविष्णे यद्रूपावच्छिन्निरूपिताविषयकालापिका प्रकृतान्वितित्वव्यापकप्रतिबद्धिका निरूपितप्रतिबन्धकः तद्रूपावच्छिन्नत्वं दोषसामान्यलक्षणम् इति लभ्यते। अत्र भट्टाचार्यैः तृतीयार्थः अवच्छेदकत्वं तच्च अवच्छेदकत्वम् अनतिरिक्तोक्तिध्रुवमिति सिद्धान्तितम्। एवं स्थिते प्रमेयदृष्टिविचारे उदासीने अतिव्याप्तिः अनाहार्य अप्रामाण्यज्ञानास्कन्धितनिश्चयः इत्युक्तौ धूमाभाववृत्तिवन्निः प्रमेयः। स्थलं तु भवतो धूमान् वह्निः इति स्थलं तत्र निश्चयपदेन धूमाभाववृत्तिवन्निः प्रमेयः इत्याकारकनिश्चयः स्वीकृतः। तादृशनिश्चयीय प्रमेयत्वविशिष्ट धूमाभाववृत्तिवन्नित्वावच्छिन्ननिरूपिताविषयता यत्र वर्तते तत्र तत्र प्रकृतान्वितित्वव्यापकप्रतिबद्धिता निरूपितप्रतिबन्धकता वर्तते। अतः तद्रूपावच्छिन्नत्वं प्रमेयदृष्टिविचारे अस्ति इति उक्त्वा अतिव्याप्तिः। अतः एतद्दोषवारणाय दीर्घकारैः विशेषणीयं च तादृशविशिष्टान्तरागणितत्वेन इति अर्थम्। तस्य व्याख्यानं भट्टाचार्यः एवं करोति। ननु अनतिरिक्तोक्तिरूपावच्छेदत्वनिवेशेऽपि इति अपि न अयं दोषः अनतिरिक्तोक्तित्वकल्पे एव सम्भवति। स्वरूपसम्बन्धरूपावच्छेदत्वस्वीकारे तावत् प्रमेयत्वविचारे अतिप्रसङ्गः नास्ति। यतः प्रमेयत्वविचारनिश्चयस्य व्यभिचारनिश्चयस्य व्यभिचारविषयतात्वेनैव प्रतिबन्धकत्वमस्ति इति कृत्वा प्रमेयत्वविचारत्वावच्छेदविषयतायां प्रतिबन्धकतानिरूपितस्वरूपसम्बन्धरूपावच्छेदता न भवति। अतः अनतिरिक्तत्वरूपावच्छेदत्वपक्षे एव अयं दोषः अस्ति इति अपि न तत् सूचितमस्ति। एवं कुत्र पुनः अत्र प्रमेयदृष्टिविचारे अतिव्याप्तिः भवति। अत्र कल्पे एव भवति। स्वरूपसम्बन्धरूपवच्छेदकल्पे नास्ति इत्यपि न पूर्वोक्तरीत्या इदानीं महाविशिष्ट अतिव्याप्तिवारणादिकं यद्यपि जातं तथापि इदानीं दोषान्तरमस्ति। परन्तु अयं दोषः स्वरूपसम्बन्धरूपावच्छेदकल्पे नास्ति इत्यपि एवमेव इदानीं प्रमेयत्वविचारे अतिव्याप्तिः भवति। अतः एकदोषवारणः विशिष्टान्तरागणितत्वं निवेशनीयम् इत्युक्तम्। तत्र विशिष्टान्तर इत्यत्र अन्तरपदम् अनन्तरं तादृशविशिष्टान्तरागणितत्वेन इति तादृशत्वं किमर्थम् अनन्तरम् अघटितत्वम् इति स्वयं भट्टाचार्यः एव तत्र वदति। तत्र अन्यो विशिष्टः विशिष्टान्तरम् इति व्युत्पत्य इदानीं विशिष्टान्तरागणितत्वम् इत्यत्र अन्तर इति पदं मास्तु। विशिष्टं यत् अनुमितिप्रतिबन्धकता अनतिरिक्तोक्तिरूपं तदघटितत्वम् इति वदामश्चेत् सर्वत्र असम्भवः। यतः बाधादिषु बाधव्यभिचारादिषु समन्वयः न स्यात्। यतः विशिष्टमित्यनेन सः दोषः ग्राह्यः। तस्य दोषस्य प्रकृतान्वितिप्रतिबन्धकत्वं वर्तते। स्वस्मिन् स्वाघटितत्वं नास्ति इति कृत्वा असम्भवः स्यात् इति कृत्वा अन्तर्पदं योजितम्। तर्हि अन्यो विशिष्टः विशिष्टान्तरम् इति व्युत्पत्य अन्तरशब्दस्य भेदवदर्थकत्वं। तर्हि एवं सति पुनः प्रमेयत्वविचारे अतिव्याप्तिः तदवस्थेव स्यात्। यतः विशिष्टान्तरमित्यनेन प्रमेयत्वविचारस्य व्यभिचारस्य च विशिष्टं शुद्धः नातिरिच्यते इति नियमेन अभेदात् विशिष्ट भिन्नः इति चेत् अवश्यमेव तत् बाधादिकमेव ग्राह्यं भवति। तदघटितत्वं पुनः प्रमेयत्वविचारे आगतमिति कृत्वा अतिप्रसङ्गातः पारिभाषिकं रूपं भट्टाचार्यः वदति स्वावच्छिन्नविषयकप्रतीतिविषयतावच्छेदक अर्थकं तत् इत्यादि।
तर्हि स्वपदेन प्रमेयत्वविशिष्टव्यभिचारकस्य ग्रहणे स्वावच्छिन्नविषयिणी प्रतीतिः शुद्धव्यभिचारविषयिणी प्रतीतिः प्रतीतिविषयतावच्छेदकं धूमाभाववृत्तिवन्नित्वं तच्च प्रकृतान्वितित्वव्यापकप्रतिबन्धितानिरुक्तप्रतिबन्धकताव्यतिरिक्तोक्तिविषयतावच्छेदकं भवति तदवच्छिन्नविषयिणी प्रतीतिः पुनः प्रमेयत्वविशिष्टविचारप्रतीतिः न भवति इति कृत्वा उदासीने प्रमेयत्वविशिष्टविचारः अतिव्याप्तिः वादादिषु समन्वयः भवति स्वपदेन हर्दो वन्यमान् धूमादिचित्र वन्यभावदर्तकस्य स्वपदेन ग्रहणे स्वावच्छिन्नविषयिणी प्रतीतिः हर्दो धूमाभावान् इति स्वरूपादिविषयकप्रतीतिः तत्प्रतीतिविषयतावच्छेदकं तच्च प्रकृतान्वितिप्रतिबन्धकतावच्छेदकं धूमाभावदर्तकत्वं तदवच्छिन्नविषयकप्रतीतिः हर्दो वन्यभावान् इति पादविषयकप्रतीतिः प्रतीतिविषयतावच्छेदकं वन्यभावदर्तकत्वं जातमिति कृत्वा विशेषदलघटक यद्रूपतेन तस्य ग्रहणं सम्भवति तद्रूपावच्छिन्निरूपताविषयताव्यापिका प्रकृतान्वितित्वव्यापकप्रतिबन्धिता निरुक्ता प्रतिबंधकता तद्रूपावच्छिन्नत्वमादाय समन्वयः विशिष्ट सदृशं विशिष्ट भिन्नं च ग्राह्यम् इति स्वीकृतमस्ति अधिदासं समीचीनम् अत एव स्वावच्छिन्नाविषयप्रतीतिविषयतावच्छेदकं यत् प्रकृतान्वितित्वव्यापकप्रतिबद्धता तदपि योजनीयं सः अर्थः तदेव तैरुक्तरीत्या अयमप्यर्थः एतैरुक्तरीत्या लब्धः किल स्वावच्छिन्नाविषयप्रतीतिविषयतावच्छेदकं यत् प्रकृतान्वितित्वव्यापकप्रतिबद्धतानिवृत्तप्रतिबन्धकता अनन्यप्रवृत्तिविषयता निरूपतावच्छेदकं चर्था कथं लब्धः भवद्विरुक्तरीत्या तद्भिन्नं तत्सदृशं विशिष्टसदृशमित्युक्तौ विशिष्टस्य यादृशं इदानीं जातं किल सदृशमपि जातं किल अत एव इदमपि दलं निविष्टम् उदासीन असङ्ग्रहाय समीचीनं मया तैरुक्तं समर्थितं भोः तैः किमुक्तं तद् भिन्नं तत्सदृशं च इत्युक्तौ अत एव लक्षणे इदमपि योजितम् इति तैरपि इदमेव उक्तं विशिष्टान्तरमिति अन्यथा किं भवति स्वावच्छिन्नाविषयकप्रतीतिविषयतावच्छेदकं यत् तावन्मात्रमेव अर्थः लभ्येत परन्तु इदानीं किमुक्तं स्वावच्छिन्नाविषयकप्रतीतिविषयतावच्छेदकं यत् इदमपि निविष्टं प्रकृतान्वितित्वव्यापकप्रतिबद्धता निरूपताप्रतिबन्धकता अनतिरिक्तवृत्तिविषयता तद् तादृशपदेन लभ्यते प्रकृतान्वितिप्रतिबन्धकत्वादिकं तु तादृशविशिष्टान्तरागणितत्वेन तादृशपदेन अनुमितिप्रतिबन्धकत्वादिकं लभ्यते समीचीनं तादृश इति विशिष्टान्तरं तादृशमिति तेषाम् अभिप्रायः तद् तादृशं नाम अनुमितिप्रतिबन्धकता अनतिरिक्तवृत्तिविषयता किं भवति अन्यत् विशिष्टं विशिष्टान्तरम् अन्य शब्दस्य सदृशम् इति तावत्पर्यन्तम् अर्थवर्णनं न कर्तव्यम् अन्य शब्दस्य पारिभाषिक भेदवत् इत्येव अर्थः पारिभाषिक भेदवत् अथ च विशिष्टं विशिष्टम् इत्यस्य तादृशविशिष्टम् इति अर्थवर्णनं कर्तव्यं तादृश इत्यपि परिचायकम् अस्मिन् ग्रन्थे विशिष्टशब्दस्यैव परिभाषया दोषः अतएव सर्वत्र स्वम् इति लक्ष्यतावच्छेदकत्वेन अभिमतः धर्मः स्वपदेन ग्राह्यः इत्यादिकं प्रतिबन्धकतावच्छेदक स्वावच्छिन्न विषयता धर्मविशिष्टः दुष्धातोरर्थः इत्यादिकं तर्हि मेतृष्टविचारे उदासीन अतिव्याप्तिः विशिष्टं लक्षणं किमस्ति स्वम् इदानीं स्वावच्छिन्नविषयकप्रतीतिविषयतावच्छेदकम् अथ च प्रकृतान्वितित्वव्यापकप्रतिबद्धितानिरूपितप्रतिबन्धकता अनतिरिक्तोक्तिविषयतानिरूपितावच्छेदकं तदवच्छिन्नविषयकप्रतीतिविषयतावच्छेदकं यत् रूपं यत् स्वं तद्रूपावच्छिन्ननिरूपिताविषयताव्यापिका प्रकृतान्वितित्वव्यापकप्रतिबद्धितानिरूपितप्रतिबन्धकता तद्रूपावच्छिन्नत्वं दोषसामान्यलक्षणमिति विशिष्टान्तराघटितत्वघटित दोषसामान्यलक्षणम्
तत्र क्रमशः भट्टाचार्यैः तत्र स्वावच्छिन्नाविषयक इत्यत्र स्वाश्रयाविषयकत्वम् इति वदामश्चेत् कः दोषः, अनन्तरं प्रतीतिविषयतावच्छेदकम् इत्यत्र अवच्छेदकपद अदाने कः दोषः, तदवच्छिन्नविषयक इत्यनेन तदाश्रयविषयकत्वम् इति वदामश्चेत् कः दोषः, एवं प्रतीतिविषयतावच्छेदकं यद्रूपम् इत्यत्र अवच्छेदकत्वाभावे कः दोषः इति तत्र क्रमशः दलसार्थक्यचतुष्टयं प्रदर्शितं। तत् प्रसिद्धमेव अस्ति मूले इति तद् नोच्यते। ततः परं गङ्गायां कश्चित् विचारः कृतः, प्रतीतिपदं किमर्थम्, इदानीं स्वावच्छिन्न अविषयकप्रतीतिविषयतावच्छेदकं यत् प्रकृतानुमिति प्रतिबन्धकतावच्छेदकं तदवच्छिन्नविषयकप्रतीतिविषयतावच्छेदकं तत्र प्रतीतिपदाभावे कथं भवति इत्युक्तौ स्वावच्छिन्नविषयताशून्यं यत् तन्निरूपितविषयतावच्छेदकं यत् प्रकृतानुमिति प्रतिबन्धकतावच्छेदकं तदवच्छिन्नविषयकप्रतीतिविषयतावच्छेदकं यत् स्वं तद्रूपावच्छिन्ननिरूपिताविषयताव्यापकः समन्वयादिकं तु भवति। यदर्थम् इदं विशेषणं दत्तं प्रमेयविचारादिव्याप्तिवारणाय तदपि प्रयोजनं लभ्यते। कथम् इति चेत् वर्ण्यते। स्वपदेन इदानीम् आदौ समन्वयः प्रदर्श्यते। हृदो वन्यमान् धूमान् इत्युक्ते वन्यभावतरदेव समन्वयः भवति। स्वं वन्यभावतरदत्वं स्वावच्छिन्नविषयिताशून्यं यद् इत्युक्तौ धूमाभावान् रथः इत्याकारः ज्ञानमेव स्वीक्रियते। तन्निरूपित हृदो वन्यमान् धूमान् स्वरूपासिद्धिं स्वीकृत्य धूमाभावान् स्वरूपासिद्धिः धूमाभावान् रथः इति तन्निरूपितविषयतावच्छेदकं धूमाभावतरदत्वं तच्च प्रकृतानुमिति प्रतिबन्धकतानतिरिक्तोक्तविषयतानिरूपितावच्छेदकं तदवच्छिन्नविषयकप्रतीतिः हृदो वन्यभावान् इति प्रतीतिः प्रतीतिविषयतानिरूपितावच्छेदकं वन्यभावतरदत्वम् इति कृत्वा तद्रूपावच्छिन्ननिरूपिताविषयताव्यापकः प्रकृतानुमितित्वव्यापकप्रतिबन्धितानिरूपितप्रतिबन्धकः रूपावच्छिन्नत्वं वन्यभावतरदे बाधे अस्ति इति समन्वयः जातः। प्रमेयतिष्ठविचारे नातिव्याप्तिः स्वं प्रमेयतिष्ठविचार स्वावच्छिन्नविषयताशून्यं यत् धूमाभाववृत्तिवन्येति शुद्धव्यभिचारविषयकप्रतीतिः तन्निरूपितविषयतावच्छेदकम् अतः प्रतीतिः न भवति। धूमाभाववृत्तिर्वन्य प्रमेयः अनावश्यकं अनावश्यकं न तद् भवति वा न न इदानीम् अतिव्याप्तिवारणमपि भवति। तादृशविषयताशून्या प्रतीतिः इत्युक्तौ इयं प्रतीतिः भवति वा न वा? का प्रतीतिः? धूमाभाववृत्तिर्वन्यः प्रमेयः तन्न भवति न भवति तदेव मया न भवति। शुद्धव्यभिचारविषयकप्रतीतिः भवति। प्रतीतिविषयतावच्छेदकं शुद्धव्यभिचारत्वं तद् आदाय दोषवारणमपि जानीमः। तर्हि किमर्थं प्रतीतिपदं देयम् इति चेत् प्रतीतिपदं तादृशविषयताशून्यत्वं स्वरूपसम्बन्धेनैव ग्राह्यम् इति एतद् लाभाय प्रतीतिपदं निवेशनीयम्। अन्यथा किं भवति इत्युक्तौ सर्वत्र असम्भवः। कथं स्वं वन्यभावतरदत्वं स्वावच्छिन्नविषयताशून्यं यत् इत्युक्तौ कालिकेन हृदो वन्यभावान् इति प्रतीतिः पुनः प्रतीतिविषयतावच्छेदकं वन्यभावतरदत्वं तच्च प्रकृतानुमिति प्रतिबन्धकतावच्छेदकं भवति तदवच्छिन्नविषयकप्रतीतिविषयतावच्छेदकं स्वस्मिन् आयातम् इति कृत्वा सर्वत्र असम्भवः इत्युक्ते। अस्तु तर्हि एतद्दोषवारणे किं करिष्यामः? उत्तरत्र तदवच्छिन्नविषयकप्रतीतिविषयतावच्छेदकम् अस्ति खलु तत्रापि प्रतीतिपदम् अनादाय तत्रापि तदवच्छिन्नविषयताशून्यं यत् तत् निरूपितविषयतावच्छेदकम् इति वदामः तर्हि दोषवारणं भवति। कथं? स्वपदेन वन्यभावतरदत्वं पूर्वोक्तरीत्या गृहीतं स्वावच्छिन्नविषयताशून्यम् इत्युक्तौ कालिकेन हृदो वन्यभावान् इति प्रतीतिः प्रतीतिविषयतावच्छेदकम् अथ च अनुमिति प्रतिबन्धकतानतिरिक्तोक्तविषयतानिरूपितावच्छेदकं वन्यभावतरदत्वं तदवच्छिन्नविषयताशून्यं यद् इत्युक्तौ पुनः कालिकेन हृदो वन्यभावान् इत्याकारकप्रतीतिः प्रतीतिविषयतावच्छेदकं वन्यभावतरदत्वं जातम् इति कृत्वा तस्य स्वपदेन ग्रहणं सम्भवति इति कृत्वा असम्भवः वारितः। अतः इदानीं प्रतीतिद्वयं न निविष्टमिति कृत्वा तद् अनिवेशप्रयुक्तलाघवमस्ति अनन्तरं समन्वयादिकमपि भवति। तर्हि प्रतीतिपदं किमर्थम् इति प्रश्नः कृतः। तत्र समाधानमुच्यते विशिष्टान्तरागणितत्वं किमर्थं निविष्टं? प्रमेयतिष्ठविचारे अतिव्याप्तिवारणाय तुल्ययुक्ते प्रमेयतिष्ठविचारे अतिव्याप्तिः स्यात्। स्वं प्रमेयतिष्ठविचारत्वं स्वावच्छिन्नविषयताशून्यम् इत्युक्तौ कालिकेन धूमाभाववृत्तिवन्यः प्रमेयः इत्याकारकप्रतीतिः स्वीक्रियताम्। प्रतीतिविषयतावच्छेदकं प्रमेयतिष्ठधूमाभाववृत्तिवन्यत्वं तच्च प्रकृतानुमिति प्रतिबन्धकतानतिरिक्तोक्तविषयतानिरूपितावच्छेदकं तदवच्छिन्नविषयकप्रतीतिः इत्युक्तं। कालिकेन तादृशविषयताशून्यं यत् इत्युक्तौ किं स्वीकृतं भवद्भिः? प्रमेयतिष्ठधूमाभाववृत्तिवन्यविषयकप्रतीतिः। तत्रापि कालिकेन एतादृशविषयता अस्ति किल? न विषयताशून्यप्रतीतिः कथं भवति तत्?
स्वावच्छिन्न विषयता शून्यं यत् इदानीं तथा नोक्तं स्वावच्छिन्नविषयताशून्यं यत् इत्युक्तौ किमपि न भवति किमपि न भवति कालिकेन इदं कालिकेन सर्वत्र वर्तते खलु विषयता विशिष्टान्तरतावच्छेदकं पुनः तदेव भवति किल भवति चेदपि उत्तरत्रापि इदानीं प्रतीतिपदं नास्ति पुनः कालिकेन सा एव प्रतीतिः ग्रहीतुं शक्यते अवच्छेदकत्वं तत्र उपादेतुं शक्यते स्वावच्छिन्नविषयताशून्यं यत् एतत् किं तत् कालिकेन हर्दोऽन्यभावान् वादस्थले अत्र प्रकृते कालिकेन धूमाभाववृत्तिवन्निः प्रमेयः इति इत्येव तादृशवन्यभावतरत्वावच्छिन्नविषयताशून्यं विषयिता कालिकसम्बन्धेनैव वर्तते इति भवद्भिरुच्यते कालिकेन तादृशज्ञाने अस्ति विषयताशून्यं किं तर्हि विषयताशून्यं किम् विषयताशून्यतो आगतः किल इदानीं विषयताशून्यतो नाम विषयत्वाभावस्य कालिकसम्बन्धः इदानीं मम प्रश्नः कालिकेन विषयता सर्वत्र वर्तते किल इति विषयता शून्यज्ञा विषयतावत्यपि वर्तते विषयता शून्येपि वर्तते कालिकेन एषा विषयता तर्हि कालिकेन विषयता शून्यं किं भवति न इदानीं विषयता शून्येपि भवति विषयतावत्यपि भवति न अतः क्लेशः इदानीं प्रतीतिपदं कथञ्चित् निवेष्टव्यम् कालिकेन घटः इत्युक्तौ घटशून्येपि भवति घटवत्यपि भवति एवमेव अत्रापि कालिकेन विषयता शून्येपि वर्तते विषयतावत्यपि वर्तते तर्हि विषयताशून्यं किम् काले द्रव्यत्वाभावः कालिकसम्बन्धेन वर्तते इति वदतां मते शून्यत्वं कालिकसम्बन्धेन आगच्छति अत्र कश्चन प्रश्नः भगवद्ज्ञाने नित्यज्ञानमस्ति किल तत्र कालिकसम्बन्धः न भवति विषयताशून्यं विषयताशून्यशब्देन विषयत्वाभावस्य देशविषयणतार्थं अधिकरणम् एवं तच्च आत्मनीयं ज्ञानम् नित्यज्ञानं न भवति चेत् अद्वितीयज्ञानमादाय तत्र उपादेतुं शक्यते इति तर्हि प्रमेत्यष्टविचारे अतिव्याप्तिः तदवस्थैव स्यात् यतः स्वं स्वीक्रियते चेत् अन्यतावच्छेदकमागच्छति इदानीं यद् स्वीकृतम् इदानीं वन्यभावान् हृदः स्वीकृतं सत्यं विषयताशून्यं यत् इत्युक्तौ अतीतं दलमस्ति किल अन्यव्यापकप्रतिवचनं तद्भवति इदानीं ज्ञाने कथं भवति वा ईश्वरीयज्ञाने कथं भवति ईश्वरीयज्ञाने ईश्वरीयज्ञाने भवति चेत् चिन्ता शङ्कितम् इदानीं भवती प्रसिद्धिः कृता यतः नित्यानुयोगिककालिका अस्वीकारात् तत्र नित्यज्ञानं स्वीकृतं ऐश्वर्यज्ञानं स्वीकृतं परन्तु इदं दलम् आगच्छति किल अनुमितिप्रतिबन्धतावच्छेदकविषयतानिरूपतावच्छेदकत्वम् आगच्छति वा नित्यज्ञानम् आगच्छति किल पुनः क्लेशः अस्ति पदम् एवम् एवं विषयता तु अस्ति इच्छावारणाय तु प्रकारान्तरं गङ्गायां प्रदर्शितमस्ति एवं तदपि उत्तरं दलमस्ति खलु अनुमितिप्रतिबन्धकतावत् अवच्छेदकविषयकानिरूपतावच्छेदकम् इति यदा वदामः तर्हि इच्छीयविषयतायां तु इदं सर्वं भवति प्रतीतिः स्वीक्रियते ज्ञानं स्वीक्रियते इच्छा स्वीक्रियते ज्ञानविषयतावच्छेदकं तादृशविषयतानिरूपकतावच्छेदकं एवं इच्छाविषयतावच्छेदकम् इच्छानिरूपकतावच्छेदकं तथा न भवति चेत् दोषः परन्तु यद्यदिति न वदामश्चेत् पुनः क्लेशः अस्ति प्रमेयतुष्टविचारत्वे पुनः अतिव्याप्तिः भवेत् हरदो धूमवान् मन्येः इत्यत्र स्वपदेन धूमाभाववृत्तिवन्निः प्रमेयतुविशिष्टधूमाभाववृत्तिवन्नित्वं स्वावच्छिन्नविषयकप्रतीतिविषयतावच्छेदकं यथा शुद्धव्यभिचारत्वं तद्वत् बाधत्वमपि भवति
अतः तच्च प्रकृतानिमिति प्रतिबन्धकतावच्छेदकं भवति तद्वचनविषयकप्रीतिविषयतावच्छेदकं पुनः प्रमेयविशिष्टव्यभिचारत्वं जातमिति कृत्वा स्वावचनविषयकप्रीतिविषयतावच्छेदकं यद्यत् प्रकृतानिमिति प्रतिबन्धकतानतिरिक्तोक्तविषयता निरूपिततावच्छेदकं तत्तद्रूपावचनविषयकप्रीतिविषयतावच्छेदकमिति गङ्गायामेव साक्षात् अस्ति अनन्तरं पर्याप्त्यादिपर्यन्तमपि निवेशनीयमित्यपि अस्ति तर्हि तु इच्छायाः पालनं कथं परन्तु इच्छायाः इच्छीयविषयतायाम् इदानीं विषयतावच्छेदत्वम् अस्ति चेदपि तद् प्रकृतानुमितित्वव्यापकप्रतिबन्धकतानतिरिक्तोक्तविषयता निरूपिततावच्छेदकं न भवेत् खलु निवेशपक्षः एकः अनिवेशपक्षः पदार्थाः अनुगमादिषु तदविषयत्वाभावः एवम् तदविषयकप्रतीतिः तत्र सामान्यभावः निवेशते तर्हि यदि सत्यता एवम् इच्छायां तु अनुप्रतिबन्धकतावच्छेदत्वं नास्ति इति तेनैव वारणं भवति खलु विद्या इच्छाविषयतावच्छेदकम् इदं भवति परन्तु तद् सिद्धान्ततावच्छेदकं नैव भवति तद् अनुमितिप्रतिबन्धकतावच्छेदकं न भवति तेनैव तस्य वारणं भवेत् सिद्धान्ततावच्छेदकमेव न भवति इच्छीय विषयतात्वम् अथवा इच्छात्वं लक्षणे कथमस्ति विषयता निरूपकतावच्छेदकमिति प्रतिबन्धकतावच्छेदक विषयता निरूपकतावच्छेदकं दोषः न भवति द्वितीयस्थले प्रश्नः कुत्र तदवच्छिन्नविषयक प्रतीति तदवच्छिन्नविषयता शून्यं यत् तन्निरूपितविषयता तन्निरूपकतावच्छेदकं कालिकेन विषयता शून्यं न भवति किल कालिकेन विषयता शून्यत्वं कथम् आगच्छति इति कालिकेन एव इति गत्वा एव तन्निवेश्यते चेत् क्लेशः एव न भवति तन्निवेश्य एव किल इदानीं विचारः एवं अतः कालिकर्मणः स्वीकृत्य दोषः उच्यते इच्छा न भवति भो कालिकेन विषयतावती एव भवति इच्छा यदा कालिकसम्बन्धः अस्ति तदानीं किमपि कर्तुं न शक्नुमः वयं कालिकेन घटः घटवत्यपि अस्ति घटाभावत्यपि अस्ति एवमेव क्लेशः अत्र भवद्भिः नित्यपदार्थः स्वीकृतः परन्तु इदं विशिष्टान्तर तावच्छेदकं न भवति खलु न भवति क्लेशः अस्ति इच्छा भवति इच्छा न भवति चेत् विषयता निरूपकतावच्छेदकं पुनः तत् न जातम् अन्यथा यद्यत् सम्बन्धेन इत्युच्यते चेत् इत्युच्यते इदानीं प्रतीतिपदं मास्तु विषयता शून्यं यद्यत् सम्बन्धेन सम्बन्धसामान्येन इत्युच्यते ओहो इदानीं प्रतीतिपदं विहाय एभिः उच्यते तस्मिन् स्थाने समीचीनं भोः समीचीनम् इदानीं प्रतीतिपदं नास्ति किमुच्यते विषयता शून्यं यद्यत् अथवा यत् इति अभिरुच्यते कालिकसम्बन्धं स्वीकृत्य एभिरुच्यते कालिकसम्बन्धनिवेशे तु ग्रहणे तु बहु क्लेशः अस्ति यद्यत् सम्बन्धेन इत्युच्यताम् किं सुलभतया भोः तत् सिद्धान्तपक्षः भोः अनन्तरम् उच्यते तर्हि कालिकसम्बन्धेन इति दोषः कथम् उक्तः एभिः तदेव
इदानीं तत् त्यक्तं त्यक्तं चेत् न क्लेशः इदानीम् अथवा इत्यसम्बन्धेन इति स्वरूपसम्बन्धेन इत्युच्यते क्लेशः एव नास्ति समीचीनम् अतः उभयत्र प्रतीतिपदं भवद्भिः कालिकसम्बन्धं स्वीकृत्यैव दोषः उक्तः। एवमेवमेवं तत्तु न घटते कथम् इति संशयः आगतः अस्माकं सर्वत्रापि इदानीं सम्बन्धस्य निवेशनात् पूर्वं यत्किञ्चित् सम्बन्धसामान्येन अतः अनेन सम्बन्धेन इत्येव क्रमः भवति खलु समीचीनं तद्वदेव अत्रापि तदेव अत्रापि कालिकसम्बन्धं स्वीकृत्य दोषः अस्ति इत्युच्यते चेत् समीचीनं एवं, भवेत् कालिकसम्बन्धं स्वीकृत्य पुनः भवद्भिः किमुच्यते प्रसिद्धिः क्रियते काचन प्रतीतिः अस्ति इति भवद्भिः क्रियते यद्किञ्चित् सम्बन्धेन सम्बन्धसामान्येन सर्वत्र तथापि गत्वा नास्ति यद् अभावप्रतियोगितावच्छेदसम्बन्धः विवक्ष्यते साध्यते तत्रैव अत्र तु अभावप्रतियोगितावच्छेदः सम्बन्धः नास्ति अभाववत्वविषये विचारः एवमेवं विषयता संबंधः भवति असमानः अभिषेकज्ञानस्य परिवर्तनं विषयता संबंधः तेन किं भवति अतः उभयत्र प्रतीतिपदं निवेशनीयम् अतः स्वावच्छिन्न विषयकप्रतीतिविषयतावच्छेदकं यत् प्रकृतान्विति प्रत्यन्तः एकवारं लघु अनुगमम् उक्तवान् इत आरभ्य दशनिमेषकालं स्वीकृत्य भवद्भिः भवतां वक्तव्यांशः यः अस्ति तत् कुर्यताम् अतः प्रतीतिपदम् उभयत्र अवश्यं निवेशनीयमेव इत्युक्तम् इदानीं विशिष्टान्तरागणितत्वस्य संसर्गविधया अनुगमः प्रकृतान्वितित्वव्यापकप्रतिबद्धता निरूपित प्रतिबन्धकता वृत्तिरूपविशिष्टरूपवत्वं प्रतिबन्धकतावृत्तित्वं च रूपे स्वविशिष्ट निश्चयत्व व्यापकत्व संबंधेन स्ववैशिष्ट्यंच निश्चये स्वावच्छन विषयतावत्व संबंधेन सर्वत्र स्वपदेन रूपे अतः प्रतिबन्धकता वृत्तित्वम् इत्युक्तम् अतः रूपमेव स्वपदेन ग्राह्यम् स्वविशिष्ट धर्मावच्छिन्नविषयतावत्व स्ववैशिष्ट्यं निश्चये स्वावच्छन विषयतावत्व संबंधेन इतः परं रूपवैशिष्ट्यं रूपे रूपमित्यनेन मन्यभावदर्दत्वं तद्वैशिष्ट्यं पुनः मन्यभावदर्दत्वेव आनेयम् स्वतादात्म्य स्वविशिष्ट रूपवद् अन्यत्व उभय संबंधेन विशिष्टान्तरागतत्वम् आनेतुम् इदं सर्वं स्वविशिष्ट रूपवद् अन्यत्व उभय संबंधेन एवमेवं इदं तु गङ्गायाम् अस्ति विशिष्य अन्यत्र कुत्रापि नास्ति विवेचन्यां कुत्रापि नास्ति गङ्गायाम् अस्ति इति तदेव किञ्चित् स्वविशिष्ट रूपवद् अन्यत्व उभय संबंधेन स्वतादात्म्य स्वविशिष्ट रूपवद् अन्यत्व उभय संबंधेन स्ववैशिष्ट्यं रूपे स्वावच्छिन्न विषयक प्रतीति विषयतावच्छेदकत्व स्वकालीन प्रकृतान्वितित्व व्यापक प्रतिबन्धकता निरूपित प्रतिबन्धकता वृत्तित्व उभय संबंधेन प्रतिबन्धकता वृत्तित्वं च स्वविशिष्ट निश्चयत्व व्यापकत्व संबंधेन स्ववैशिष्ट्यं च स्वावच्छिन्नत्व संबंधेन रूपवत्वं च स्वावच्छिन्न अविषयिक प्रतीति विषयता अनवच्छेदकत्व संबंधेन समन्वयं प्रदर्शयामि प्रकृतान्विति प्रतिबन्धकता वृत्ति रूपं प्रतिबन्धकता हर्दो वन्यभावान्त निश्चय निष्ठा प्रतिबन्धकता तद्वृत्तित्वं रूपे वन्यभावदर्दत्वे अस्ति तद्विशिष्टं रूपं द्वितीयं रूपं पुनः वन्यभावदर्दत्वं तद्वत्तु वन्यभावदर्दे अस्ति इति समन्वयः वैशिष्ट्यं च प्रतिबन्धकता वृत्तित्वं च स्वविशिष्ट निश्चयत्व व्यापकत्व संबंधेन स्ववैशिष्ट्यं च निश्चये स्वावच्छिन्न विषयतावत्व संबंधेन अनेन विशेषदलं लब्धं तादृश निश्चयत्व व्यापिका प्रतिबन्धकता इति तावत् दूरं लब्धम् इतः परं रूपवैशिष्ट्यं रूपे अतः प्रथमरूपं मन्यभावदर्दत्वं द्वितीयमपि रूपं मन्यभावदर्दत्वमेव स्ववैशिष्ट्यं स्वतादात्म्य संबंधेन अस्ति स्वविशिष्ट रूपवद् अन्यत्व संबंधेन स्वं मन्यभावदर्दत्वं स्वविशिष्टं रूपम् इत्युक्तौ रूपान्तरं धूमाभावदर्दत्वं तादृश रूपवद् अन्यत्वं पुनः वन्यभावदर्दत्वे अस्ति इति समन्वयः तत् रूपवत्वम् इति उक्तं खलु आगच्छामि तत्रैव स्ववैशिष्ट्यं रूपवैशिष्ट्यं च रूपे स्वविशिष्टरूपवत्वम् इत्यत्र रूपमित्यनेन धूमाभावदर्दत्वं तत्र वन्यभावदर्दत्ववैशिष्ट्यं स्वावच्छिन्न विषयकप्रतीति विषयतावच्छेदकत्व अस्ति
एवं स्वकालीन प्रकृतान्वितित्व व्यापक प्रतिपच्चिदानिवृत्त प्रतिबंधकता वृत्तित्व संबंधेन वर्तते पक्षमाण संबंधे प्रतिबंधकता वृत्तित्वं च एवं प्रतिबंधकता वृत्तित्वं च स्वावच्छिन्न स्वविशिष्ट निश्चयत्व व्यापकत्व संबंधेन स्ववैशिष्ट्यं च स्वावच्छिन्न विषयतावृत्त संबंधेन रूपवत्वं च स्वावच्छिन्न विषयक प्रतीति विषयता अनवच्छेदत्व संबंधेन स्वम् इत्यनेन धूमाभावदर्दत्वं ग्राह्यं स्वावच्छिन्न विषयक प्रतीति विषयतावच्छेदकं किं भवति इत्युक्तौ वन्यभावदर्दत्वं तद् अनवच्छेदकत्वं पुनः धूमाभावदर्दत्वे आगतम् अतः स्वविशिष्टरूपवत् किं भवति गौरवं विशिष्ट स्वविशिष्ट रूपविशिष्ट रूपवदन्यः एवं द्वितीयरूपं तावत् विशिष्टान्तरतावच्छेदकरूपम् एवं तद्वदन्यत्वम् इति प्रकारे स्वावच्छिन्न विषयता अनवच्छेदकत्वम् इत्युक्तं द्विवारं नै प्रविष्टम् इति भाति आवच्छेदकत्वे कटके को दोषः तदेव निगन्ति अथवा स्वविशिष्ट रूपवत्वम् इत्युक्तं चेत् उत्तरत्र अत्र स्वावच्छिन्न विषयक प्रतीति विषयतावच्छेदकम् इति वदामश्चेत् समन्वयः भवति परन्तु अत्र रूपवद् अन्यत्वम् उक्तम् अनन्तरं स्वावच्छिन्न विषयक प्रतीति विषयता अनवच्छेदकत्वम् इत्युक्तं द्विधा नै प्रविष्टम् इति भाति एवम् एतादृशपरम्परायाः सम्बन्धत्व अनङ्गीकारे प्रकारमुद्रे अपि अनुगमः सुलभः इति एतावदुक्त्वा अत्रैव विरमामि सुहृद्वरेण्याः ऊरुगण्टि कल्याणशास्त्रिमहाभागानां वाक्यार्थं